सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन महात्मा, तस्य नाम सर्वत्र ख्यातम् अस्ति। कदाचित् कश्चन भक्तः तं द्रष्टुं तदीयं कुटीरम् आगतवान्। महात्मना सह सम्भाषणं कुर्वन् सः तस्यां रात्रौ तस्मिन्नेव कुटीरे वासम् अकरोत्। शयनसमयः आगतः। महात्मा तस्मै भक्ताय शयनार्थम् एकं कटं दत्तवान्। स्वयं च कटं प्रसार्य एकाम् इष्टिकाम् उपधानत्वेन स्थापयित्वा सुखेन निद्राम् अकरोत्। भक्तेन तु रात्रौ निद्रा न प्राप्ता। सः कष्टेन तां रात्रिं यापितवान्। प्रातःकालः जातः। भक्तः तं महात्मनम् उक्तवान्, महोदय, भवता किमर्थम् एतादृशं कष्टमयं जीवनं याप्यते इति। महात्मा अवदत्, किं कष्टम् अत्र? अहं सुखेन अस्मि एव। कीदृशं सुखम् एतत्? इष्टिका एव उपधानं, जीर्णः कटः एव शय्या। बहवः धनिकाः मम सुहृदः सन्ति। तान् उक्त्वा उत्तमशय्यादिकम् अहं व्यवस्थापयिष्यामि। महात्मा क्षणं विरम्य अवदत्, मद्विषये भवतः सदभिप्रायः स्तुत्यः एव। किन्तु एतत् वद, भवतः सुहृद्भ्यः मह्यं च येन धनादिकं दत्तं स्यात् सः तु एकः एव ननु? आम्, सः भगवान् तु एकः एव। सः धनदानादिविषये मां विस्मृतवान्। भवत्सुहृदः च विशेषतः स्मृतवान् इति किं मया चिन्तनीयम्? यदि सः मां विस्मृतवान् एव स्यात् तर्हि मया सः किमर्थं स्मर्येत? स्मारणे को दोषः? दोषः अस्ति उत न इति तु अन्यः विषयः। तस्मै यद् रोचते तदेव मह्यमपि रोचते। तेन यद् दत्तं तदेव मम परमप्रियं। परमप्रिये वस्तुनि स्थिते अन्यस्य वस्तुनः याचनस्य का आवश्यकता? इदानीं यावत् स्यात् तावता एव अहं नितरां सन्तुष्टः अस्मि इति अवदत् सः महात्मा। एतादृशस्य चिन्तनस्य कारणतः एव भवान् महात्मा जातः असि इति स्वगतं वदन् सः भक्तः महात्मानं नमस्कृत्य ततः निर्गतवान्।